गणेशपुराणं क्रीडाखण्ड चतुष्षष्टितमोऽध्यायः अष्टसिद्धीनां पराजयः। कावाच कालान्तकेन दैत्येन प्राक्काम्येन परस्परं कालान्तको विजयेते प्राक्काम्यं यावदेव हि तावत् साहाय्यमकरोत् वशित्वं वेगवत्तरं तत्याज गिरिशृङ्गं तन्मस्तके हस्तलघवात् तेन कालान्तको भूमौ सहसा निपपातः रुधिराक्तं द्विधाभूतं दृष्ट्वा कालान्तकं तदा आहाकारो महानासीत् दैत्यसेनाचरेष्वथ मुसलो नाम दैत्येशो भल्लश्चैवापरोऽसुरः मयिमा चैव चत्वारो ययुर्युद्धाय सादराः प्राक्काम्येन ययुधिरेनेकशस्त्रप्रहारिणः असंख्याता हता देवाः पतिता भग्नवृक्षवत् असृजलप्रवाहिन्ये आसन्नद्य सहस्रशः ईशिता च वशित्वं च विभूतिश्च ययुस्ततः साहाय्यं चक्रिरे तस्य प्राक्काम्यस्य तदायुधी चत्वार पर्वतास्ताभिश्चतुर्ष्वपि निपातिताः तैश्च ते चूर्णिता सर्वे गता स्वर्गं सुदुर्लभम् अणिमातोषिकां धृत्वा कर्दमस्य रणे बलात् अपाटी सहसा भूमौ शतधा स व्यशीर्यत अस्रवत् रुधिरं वक्त्राल् लुट्टन् प्राणां जहौ तदा मयिमा लघिमा चैव गरिमा वृक्षसञ्चयान् यक्ष्मासुरे तालजङ्घे दीर्घदन्ते न्यपातयन् ततः घण्टासुरो रक्तकेशो दैत्योऽथ दुर्जयः आययो सर्वसैन्यानि निःश्वसन्तो महाबलाः तैराहतं बलं दृष्ट्वा वशितासिद्धिबुद्धयः मुष्टिघातैर्निजघ्नुस्ता भालदेशे दृढं तदा तेऽपि भूमौ निपतिताः शतधा चूर्णितास्तदा ततो जगर्जो सर्वास्ता जयं लब्धा स्वशक्तितः विनायको विजयते सर्वास्ता एवमुचिरे अन्ये क्षुद्रतरा दैत्यास्तेऽपि ताभिर्विनाशिताः पुनः सर्वे दैत्यसिंहाः सिद्धिसेनां व्यनाशयन् कोलाहलो महानासीत् सेनयोरुभयोरपि हन्तो निघ्नन्तो बध्नन्तो सावधाना भवन्त्विति प्रादुरासीत् ततश्चाग्निः शस्त्रसङ्घर्षसम्भवः भग्ने शस्त्रे मल्लयुद्धं चक्र
चक्रोर्वीरारुषान्विताः पुनश्चाणीयतं युद्धं परस्परविनाशनम् अभावत्तु मूलं सूर्यस्ततश्चास्तमयं गतः अन्धकारेण महता दिशो व्याप्ता समन्ततः ततो दिव्यौषधिर्गृह्य निजघ्नस्ते परस्परम् अहोरात्रत्रयं घोरं युद्धमासीन्निरन्तरम् असृङ्नद्यो दशदिशो याता वीरवहास्तदा केटकूर्मा खड्गजशाः शिरःकमलशोभिताः गजग्राहा प्रेतकाष्ठाः केशशैवलराजिताः भीरुभीतिकरावीरमहाहर्षविवर्धनाः ततो जयत्सु देवेषु सर्वदा बलशालिषु देवान्तको ययौ चिन्तां तर्कयामास चेतसि येन सर्वे देवगणा जितास्ते स्वप्रभावतः क्वेयं तत्र बालमाया सामान्या जनमोहिनी अष्टसिद्धि सर्वसैन्यम् इदानीं नाशयाम्यहम् धृत्वा विनायकं बालं गमिष्यामि स्वमालयम् एवमुक्त्वा खड्गपाणिः स्वनेनापूरयन् दिशः आययौ परसैन्याणि निघ्नं खड्गेन सर्वशः भयेन मूर्छितदेवा निपेतुर्धरणीतले स्मृत्वा विनायकं देवं जहुप्राणांस्तु केचन असृङ्नदीवः केचित् स्वर्गं गतासुराः केचिद्दैत्यं विलोक्यैव जहुर्जीवितमात्मनः तथा भग्ना देवसेना पपाल च दिशो दश सोऽपि दैत्ये खड्गपाणिर्निघ्नन् पृष्ठे जघानताम् गरिमात्तन्निरीक्ष्याथ पर्वतं वृक्षसङ्कुलम् तत्याज दैत्याहे स खड्गेन शतधाच्छिनत् ततोऽष्टसिद्धय क्षुब्धास्तत्यजुः पर्वतान् बहून् चिच्छेद त्वरया तान् स खड्गाघातेन लाघवात् उड्डीय महिमा तस्य स्कन्धे स्थित्वा तमाददे खड्गं दैत्ये खराचिघ्रम् अन्तर्धानं ययौ तदा बलाचिक्षेपतं खड्गं तस्य दैत्यस्य मस्तके स एव शतधा जातो न तु मूर्धां तदद्भुतं शरवृष्टिं तदा दैत्यो भग्नपृष्ठश्चकारः एकैकस्यां दश पञ्चसप्त शराणसा क्षिप्त्वा व्याकुलायां चक्रे ततस्तभुवि पेतिरे ततो देवा युयुधिरे पतिता स्वष्टसिद्धिषु मुहूर्तात् सावधानास्ता ययोर्देवं विनायकम् तामोदन्तं परिज्ञाय बुद्धिप्रोचे विनायकम्
कथं विचारस्तस्ये स्याद्यत्र बुद्धिर्न दृश्यते कथं विचारस्तस्य स्यात् यत्र बुद्धिर्न दृश्यते पराजिता सिद्धयस्ते देह्यनुज्ञां प्रजाम्यहम् योद्धुं दैत्येन तेनाथ पौरुषं चास्य लक्षये योद्धुं दैत्येन तेनाथ पौरुषं चास्य लक्षये इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते 64तमोऽध्यायः।